अथ 63तमः सर्गः। प्रतिबुद्धो मुहूर्तेन शोकोपहतचेतनः अथ राजा दशरथः सचिन्तामभ्यपद्यत। रामलक्ष्मणयोश्चैव विवासाद्वासवोपमम् आपेदे उपसर्गस्तम् तमः सूर्यमिवासुरम्। सभार्ये हि गते रामे कौसल्याम् कोसलेश्वरः विवक्षुरसि तापाङ्गीम् स्मृत्वा दुष्कृतमात्मनः। स राजा रजनीम् षष्ठीम् रामे प्रव्राजिते वनम् अर्धरात्रे दशरथः सोऽस्मरद्दुष्कृतम् कृतम्। स राजा पुत्रशोकार्तः स्मृत्वा दुष्कृतमात्मनः कौसल्याम् पुत्रशोकार्तामिदम् वचनमब्रवीत्। यदा चरति कल्याणि शुभम् वा यदि वा शुभम् तदेव लभते भद्रे कर्ता कर्मजमात्मनः। गुरुलाघवमर्थानामारम्भे कर्मणाम् फलम् दोषम् वा यो न जानाति स बाल इति होच्यते। कश्चिदाम्रवणम् छित्त्वा पलाशांश्च निषिञ्चति पुष्पम् दृष्ट्वा फले गृध्रः स शोचति फलागमे। अविज्ञाय फलम् यो हि कर्मत्वेवानुधावति स शोचेत्फलवेलायाम् यथा किंशुकसेचकः। सोऽहमाम्रवणम् छित्त्वा पलाशांश्च न्यषेचयम् रामम् फलागमे त्यक्त्वा पश्चाच्छोचामि दुर्मतिः। लब्धशब्देन कौसल्ये कुमारेण धनुष्मता कुमारः शब्दवेधीति मया पापमिदम् कृतम्। तदिदम् मेनु सम्प्राप्तम् देवि दुःखम् स्वयम् कृतम्। सम्मोहादिह बालेन यथा स्याद्भक्षितम् विषम् यथान्यः पुरुषः कश्चित् पलाशैर्मोहितो भवेत् एवम् मयाप्यविज्ञातम् शब्दवेद्यमिदम् फलम्। देव्यनूढा त्वमभवो युवराजो भवाम्यहम् ततः प्रावृडनुप्राप्ता मम कामविवर्धिनी। अपास्य हिरसान् भौमान् स्तप्त्वा च जगदंशुभिः परेताचरिताम् भीमाम् रविराचरते दिशम्। उष्णमन्तर्दधे सद्यः स्निग्धा ददृशिरे घनाः ततो जहशिरे सर्वे भेकसारङ्गबर्हिणः। क्लिन्नपक्षोत्तरा स्नाता कृच्छ्रादिवपतत्रिणः वृष्टिवातावधूताग्रान् पादपानभिपेदिरे पतितेनाम्भसाच्छन्नः पतमानेन चासकृत्। आबभौ मत्तसारङ्गस्तोयराशिरिवाचलः पाण्डुरारुणवर्णानि स्रोतांसि विमलान्यपि शुश्रुवुर्गिरिधातुभ्यः सभस्मानि भुजङ्गवत्। तस्मिन्नतिसुखे काले धनुष्मानिषुमान् रथी व्यायामकृतसङ्कल्पः सरयूमन्वगाम् नदीम्। निपाने महिषम् रात्रौ गजम् वाभ्यागतम् मृगम् अन्यद्वाश्वापदम् किञ्चिज्जिघाम् सुरजितेन्द्रियः। अथान्धकारे त्वश्रौषम् जले कुम्भस्य पूर्यतः अचक्षुर्विषये घोषम् वारणस्येव नर्दतः। ततोऽहम् शरमुद्धृत्य दीप्तमाशीविषोपमम् शब्दम् प्रति गजप्रेप्सुरभिलक्ष्यमपातयम्। अमुञ्चन्निशितम् बाणमहमाशीविषोपमम् तत्र वागुषसि व्यक्ता प्रादुरासीद्वनौकसः। हाहेत्यपततस्तो ये बाणाद्व्यथितमर्मणः तस्मिन्निपतिते भूमौ वागभूत्तत्र मानुषी। कथमस्मद्विधे शस्त्रम् निपतेच्च तपस्विनी। प्रविविक्ताम् नदीम् रात्राबुदाहारोऽहमागतः इषुणाभिहतः केन कस्य पापकृतम् मया। ऋषेर्हिन्यस्तदण्डस्य वने वन्येव जीवतः कथम् नु शस्त्रेण वधो मद्विधस्य विधीयते। जटाभारधरस्यैव वल्कलाजिनवाससः को वधेन ममार्थी स्यात् किम् वा स्यापकृतम् मया। एवम् निष्फलमारब्धम् केवलानर्थसंहितम् न क्वचित् साधु मन्येत यथैव गुरुतल्पगम्। नेमम् तथानुशोचामि जीवितक्षयमात्मनः मातरम् पितरम् चोभावनुशोचामि मद्वधे। तदेतन्मिथुनम् वृद्धम् चिरकालभृतम् मया
मयि पञ्चत्वमापन्नेकाम् वृत्तिम् वर्तयिष्यति वृद्धौ च माता पितरावहम् चैकेषु नाहतः केन स्म निहताः सर्वे सुबालेनाकृतात्मना ताम् गिरम् करुणम् श्रुत्वा मम धर्मानुकाङ्क्षिणः कराभ्याम् सशरम् चापम् व्यथितस्यापतद्भुवि तस्याहम् करुणम् श्रुत्वा ऋषेर्विलपतो निशि सम्भ्रान्तः शोकवेगेन भृशमासम् विचेतनः तम् देशमहमागम्य दीनसत्त्वः सुदुर्मनाः अपश्यमिषुणा तीरे सरैवास्तापसंहतम् अवकीर्णजटाभारम् प्रविद्धकलशोदकम् पांसु शोणितदिग्धाङ्गम् शयानम् शल्यवेधितम् समामुद्वीक्ष्य नेत्राभ्याम् त्रस्तमस्वस्थचेतनम् इत्युवाच वचः क्रूरम् दिधक्षन्निव तेजसा किम् तवापकृतम् राजन्वने निवसता मया जिहीर्षुरम्भो गुर्वर्थम् यदहम् ताडितस्त्वया एकेन खलु बाणेन मर्मण्यभिहते मयि द्वावन्धौ निहतौ वृद्धौ माता जनयिता च मे तौ नूनम् दुर्बलावन्धौ मत्प्रतीक्षौ पिपासितौ चिरमाशाम् कृताम् कष्टाम् तृष्णाम् सन्धारयिष्यतः न नूनम् तपसो वास्ति फलयोगः श्रुतस्य वा पिता यन्मान्न जानीते शयानम् पतितम् भुवि जानन्नपि च किम् कुर्यादशक्तश्चापरिक्रमः भिद्यमानमिवाशक्तस्त्रातुमन्यो नगोनगम् पितुस्त्वमेव मे गत्वा शीघ्रमाचक्ष्व राघव न त्वामनुदहेत्क्रुद्धो वनमग्निरिवैधितः इयमेकपती राजन् यतो मे पितुराश्रमः तम् प्रसादय गत्वा त्वम् नत्वा सङ्कुपितः शपेत् विशल्यम् कुरु माम् राजन्मर्म मे निशितः शरः रुणद्धि मृदु सोत्सेधम् तीरमम्बुरयो यथा सशल्यः क्लिश्यते प्राणैर्विशल्यो विनशिष्यति इति मामविशच्चिन्ता तस्य शल्यापकर्षणे दुःखितस्य च दीनस्य मम शोकातुरस्य च लक्षयामास सर्षिश्चिन्ताम् मुनिसुतस्तदा ताम्यमानम् समाम् कृच्छ्रादुवाच परमार्थवित् सीदमानो विवृत्ताङ्गो चेष्टमानो गतः क्षयम् संस्तभ्य शोकम् धैर्येण स्थिरचित्तो भवाम्यहम् ब्रह्महत्या कृतम् तापम् हृदयादपनीयता न द्विजातिरहम् राजन्मा भूत्ते मनसो व्यथा शूद्रायामस्मि वैश्येन जातो नरवराधिप इतीव वदतः कृच्छ्राद्बाणाभिहतमर्मणः विघूर्णतो विचेष्टस्य वेपमानस्य भूतले तस्य त्वाताम्यमानस्य तम् बाणमहमुद्धरम् समामुद्वीक्ष्य सन्त्रस्तो जहौ प्राणांस्तपोधनः जलार्द्रगात्रम् तु विलप्य कृच्छ्रम् मर्मव्रणम् सन्ततमुच्छ्वसन्तम् ततः सरैवाम् तमहम् शयानम् समीक्ष्य भद्रे सुभृशम् विषण्णः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 63तमः सर्गः।